नो मन्त्रे समूजन्तु हानाथेनुर्वाग्यस्म अस्मिन् देवालये दुर्गामल्लेश्वरस्वामिदेवता सन्निधौ अस्मिन् वर्तमानं वर्तमानव्यवहारिकचान्दमाने स्वस्ति श्रीक्रोधिनामसंवत्सरे उत्तरायणे वसन्त ऋतु चैत्रमासे शुक्लपक्षे द्वितीयायां शुभवासरयुक्तायां सौम्यवासरयुक्तायां शुभनक्षत्र शुभयोगशुभकरणं गुढविशेषणविशिष्टायां शुभदिनौ परमेश्वरबुद्धिश्च परेश्वरप्रीत्यर्थं श्रीमान श्रीमद गोत्रह नाम ாயணுமேசை மஹேந்திரா சதவீத காமசஞ்சீவரோர

महाजितिर्माश्विया महाबला महाबुद्धिर्मा योगीश्वरे महामंत्र महायला महायावक्र राध्या महाभैरव पूजा महाकल महा साक्षिणी महा राहि जीव त्रिपुर सुंदरी षष्टि महाजत शिगो योगी गणदेव आगद

I don't

आत्मन्नात्मन्नित्यामन्त्रजत तस्मै सप्तमगो होतः प्रत्यशृणोतु स सप्तहूतोहरु सप्तहो दोह वैरामैषः तम् वारम् सप्त हूतगौ सन्तौ सप्तहोदेत्या चक्षरे परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयत तरस्मै सरस्तगो होतः प्रत्यशृणोतु षड्ढोरो भवतु षडढोरो हवैरामैषः तम् वा एकम् षड्ढोरघो सन्तौ ऋष्ढेक्षेण पर प्रिया आपन्ना बंद मंत्रयत तस्म पंचम हूद प्रत्यशणत तो, स पंच हूद पंचहोता हवैना महिषा संभाएं संपंजा हो तागु संतों पंजा होते प्याज शबे परोक्षे ना परोक्ष प्रिय वही देवा आत्मना आत्मनित्या मंत्रयना समय जर्दर भजो हो ताप्रत्याशुनों तो सच्चदो